व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य द्वितीयपादस्य व्याख्यानं चलति। तत्रापि तदस्यास्तस्मिन्निति मतुप् इति सूत्रस्य विचारः प्रवर्तते। पूर्वदिने अस्य अस्मिन् इति अर्थनिर्देशस्य उपरि विचारः सञ्जातः, अथ च अस्ति ग्रहण विषये विचारः सञ्जातः। तत्रैव अस्ति ग्रहण विषये एव साम्प्रतम् अग्रेपि विचारः भगवता भाष्यकारेण उपस्थाप्यते। इदं तर्हि प्रयोजनं सम्प्रति सत्तायां यथा स्यात् भूत भविष्यत् सत्तायां मा भूत्। तात्पर्यं किमस्ति एतस्य? अस्ति इत्यनेन वर्तमानकालः सत्ताक्रिया च उपलक्ष्यते अत्र अस्ति इति पदे। अतः क्रिया विषये न काचित् विप्रतिपत्तिः, किन्तु वर्तमान काले विषये विप्रतिपत्तिः वर्तते। वर्तमान काल की या सत्ता तद विषये तु प्रयोगः मतु प्रत्ययः स्यात्, किंतु भूतकाल की या सत्ता भविष्यत् काल की या सत्ता तत्र न भविष्यति इति धिया इयं जिज्ञासा अत्र उत्थापिता वर्तते। इदं तर्हि प्रयोजनं सम्प्रति सत्तायां यथा स्यात्, सम्प्रति सत्तायां नाम वर्तमान काल की या सत्ता तस्याम् अत्र मतु प्रत्ययः स्यात्। भूत भविष्यत् सत्तायाम् अर्थात् भूतकाल की भविष्यत् काल की या सत्ता तत्र न स्यात्। तत्र महाभूत गावः अस्य आसन्, गावः अस्य भवितारः, अत्र मतु प्रत्ययः भविष्यति। गावः सन्ति अस्य अत्र भविष्यति। अत्र गोमान् इति प्रयोगः स्यात्, किन्तु गावः अस्य आसन् इति गोमान्, गावः अस्य भवितारः इति गोमान्, एवं भूतः प्रयोगः अत्र न भवितुमर्हति, अनेन सिद्ध्यति। उच्यते न तर्हि इदानीम् इदं भवति गोमान् आसीत् गोमान् भविता इति प्रयोगोऽपि न स्यात्। यदा एवं विचारः क्रियते एदं प्रयोजनं तस्य यत् वर्तमानकाल की या सत्ता तत्रैव स्यात्, अन्यत्र न स्यात् इति। अग्रे तावत् विचार्यते भवति, न तु ये तस्मिन् वाक्ये। भवति किन्तु एतस्मिन् वाक्ये न भवति। यदि एतस्मिन् वाक्ये स्यात् यथा इह अस्तेः प्रयोगः न भवति गोमान् यवान् इति, एवं इहापि न स्यात्
गोमान आसीत् गोमान भविता तत्रापि न भवितुमर्हति। सति चापि अस्तेः प्रयोगे यथा इह बहुवचनं श्रूयते। अत्र अस्ति इत्युक्ते एकवचनस्यापि स्थितिः वर्तते। तो अस्ति इति प्रयोगस्य सत्त्वेपि बहुवचनं श्रूयते। गावः अस्य आसन्, गावः अस्य भवितारः, एवं इहापि स्यात् गोमान आसीत् गोमान भविता इति। तो अत्र किं करणीयम्? भविष्यदर्थे भूतार्थे च अत्र मतु प्रत्ययः भवेद् वा न वा भवेत् इति तावत् विचारः अत्र प्रवर्तते। यतोहि अत्र अयं विचारः करणीयः एव। भाष्यकारः अपि तथैव कथयति। का तर्हि इयं वाचो युक्तिः गोमान आसीत् गोमान भविता। का अत्र वाचो युक्तिः अत्र भवितुमर्हति। भाष्यकारः कथयति एषैषा वाचो युक्तिः नैषां गवां सत्ता कथ्यते। अर्थात गोमान आसीत् गोमान भविता इत्यत्र गवां सत्ता नैव कथ्यते, अपि तु गोमतः सत्ता कथ्यते। एषा वाचो युक्तिः नैषा गवां सत्ता कथ्यते। एषा गवां सत्ता न कथ्यते। तर्हि कस्य कथ्यते? गोमत सत्ता एषा कथ्यते। गोमान आसीत् गोमान भविता इत्यत्र अस्त्यत्र वर्तमानकालः अस्ति इति। अत्र वर्तमानकालः अस्ति, तत्र प्रत्ययः भवति। कथं तर्हि भूत भविष्यत् सत्ता गम्यते? यदा वर्तमानकालः अत्र विवक्षितः वर्तते तर्हि भूतकाल की सत्या सत्ता भविष्यत्काल की या सत्ता तस्य ज्ञानं कथं स्यात्? भाष्यकारः कथयति धातु संबंधे प्रत्ययः। धातु संबंधे प्रत्ययः भवन्ति। किं तात्पर्यम् एतस्य धातु संबंधे प्रत्ययः इत्यस्य? यतो धातु संबंधे प्रत्ययः इत्यस्य किमपि व्याख्यानं भाष्यकारेण पृथक्तया न कृतं वर्तते। अतः अनेन इत्थं गम्यते यः प्रत्ययः भवति धातु संबंधम् आदाय भवति। काल संबंधं वचन संबंधं वा आदाय न प्रवर्तते इति तात्पर्यं वर्तते। एतस्य संपूर्णस्य भाष्यस्य आशयं विवृणोति भाष्यकारः। भाष्यकारः यत् न तर्हि इदानीम् इदं भवति गोमान आसीत् गोमान भविता इति प्रतीकमादाय कैयटः कथयति विद्यमाने एव दत्ते तद्गवीनाम् अतीतानाम् अनागतानां प्रतिपादनाय गोमान आसीत् गोमान भविता इति प्रयोगः प्रयुज्यते। तत् प्रकृत्यर्थ संप्रति सत्तायाः अभावात् प्रत्ययस्य अप्रसंगर्थात् प्रत्ययो न स्यात्। तत्र प्रकृत्यर्थ संप्रति सत्तायाः अभावात् प्रत्यय प्रसंगः गुणधर्मस्य च प्रधाने आरोपात् आसीद् भविता इति प्रत्ययार्थस्य अतीतानागत व्यपदेशः इति चोदको मन्यते। गुणधर्मस्य प्रधाने आरोपात् आसीत् इति भविता इति प्रत्ययार्थस्य अतीत इति व्यवहारः अनागत इति व्यवहारः अत्र मन्यते भवितुमर्हति। अतएव अत्र उच्यते
यत् अत्र न तर्हि इदानीम् इदं भवति भवति इत्युक्तम्। अर्थात् अवस्थातु विद्यमानत्वेपि अवस्था विशेषस्य भूत भविष्यत्वात् आसीत् भविता इति व्यवहारः भवति। यथा ईश्वरः अयम् आसीत् इति सिद्धान्तवादी अपि कथयति। न तु एतस्मिन् वाच्ये गावः अस्य आसन् गावः अस्य भवितारः इत्यर्थे गोमान् इति प्रयोगः न भवितुमर्हति, परन्तु गावः सन्ति अस्य इति गोमान् इति यः प्रयोगः साधुत्वेन प्रतिपादितः तस्य गोमान् आसीत् गोमान् भविता इति प्रयोगः भवितुमर्हति। एवं तात्पर्यं वर्तते। गावः अस्य सन्ति गावः अस्य भवितारः इत्यत्रार्थे गोमान् इति प्रयोगः न भयात् इति कैयटः व्याख्यातवान्। अग्रे यद् भाष्यस्य कथनं वर्तते यत् तत्र भाष्यकारः कथयति यथेति इत्यादिना। यथेति इति कथनं कुत्र वर्तते भाष्यग्रन्थे? अत्र भाष्यकारः कथयति यद्ये तस्मिन् वाक्ये स्यात् यथ इह अस्तेः प्रयोगः न भवति, स्तेः प्रयोगः चेत् न भवति तदा गोमान् योमान् एवं इहापि न स्यात् गोमान् आसीत् अत्र कश्चन दोषः स्यात्। यथेति प्रतीकम् आदाय कैयटः एतस्य व्याख्यानं विदधाति। प्रत्ययान्ते नैव प्रकृत्यर्थोपाधेः प्रतीतत्वात् तदुपाधिवाचिनः प्रयोगा भावः। एवं दण्डा क्रीडा इति प्रहरणशब्दस्यापि तादृशः प्रयोगः अत्र वर्जनीयः वर्तते इति एवं रूपेण अत्र व्याख्यातवान् कैयटः। अग्रे तावत् यत् कथनं वर्तते सति चापि अस्तेः प्रयोगे यथा इह बहुवचनं श्रूयते गावः अस्य आसन् गावः अस्य भवितारः एवं इहापि गोमान् आसीत् गोमान् भविता इति प्रयोगः स्यात्। तो एतस्य व्याख्यानं करोति कैयटः। सामान्य अभिधाने विशेषागवाय दृश्यते प्रयोगः। सामान्य रूपेण ज्ञाने सति विशेष ज्ञानकरणाय तत्र प्रयोगः भवति। उत्पुच्छयते इत्यादौ असल विशेष प्रतिपादनाय व्युत्परिणाम अपि मनायते। अग्रे तावत् उच्यते यत् यथा उत्पुच्छयते इत्यादौ असल विशेष प्रतिपादनाय व्युत्परिणाम अभिमनायते इत्यादौ च प्रत्यार्थ भवन विशेषावगमाय सुदूरभीनां प्रयोगः भवति। एवं अत्रापि अतः लिखितं वर्तते एवं इहापि इति भाष्यकारः लिखति। यथा तत्र तादृशः प्रयोगः एवं इहापि न स्यात्। यथा तादृशः प्रयोगः तत्र न भवति अत्रापि न स्यात्। गोमान् आसीत् गोमान् भविता इति एतद् विषये कथयति कैयटः। गोमतः वर्तमानत्वात् आसीत् भविता इति प्रयोगानुपपत्तिः। गोमतः वर्तमानत्वात् गोमतः इति प्रयोगः गोमान् इति प्रयोगः वर्तमान काले भवति। अतः आसीत् भविता इति प्रयोगः न भवितुमर्हति। एष एव शिष्टैः प्रयुक्तः
ब्रह्मणः एवं अत्र तो अत्र गोमतः वर्तमानत्वात् आसीत् इति भविता इति प्रयोगस्य अनुपत्ति स्यात् इति प्रश्नः वर्तते। तस्य उत्तरं ददाति यत् भाष्यकारः एषा वाचो युक्तिः नैषा गवां सत्ता कथ्यते किं तर्हि गोमत् सत्तैव कथ्यते इति भाष्यस्य कथनम्। तत्र कैयटः जब भाष्यग्रन्थं व्याचक्षाणः कथयति या एषा शिष्टैः प्रयुक्ता सा एषैव वाचो युक्तिः। या शिष्टा प्रयुक्ता वर्तते सा एव वाचो युक्तिः वर्तते। यथा अस्माभिः व्याख्यायते न तु अन्यथा इत्यर्थः। यथा अस्माभिः व्याख्यायते तस्यैव तथैव ग्रहणं स्यात् न तु अन्यथा ग्रहणं भवितुम् अर्हति। अतएव नैषा गवां सत्ता कथ्यते इति वदति। नैषा गवां सत्ता कथ्यते अर्थात् साक्षात् सत्ता कथ्यते। गोमत् सत्ता इति अतीतानागता वा इति शेषः। गोमत् सत्ता एषा कथ्यते। गोमत् सत्ता इति कथं भूता गोमत् सत्ता कथ्यते? अतीतानागता या सत्ता सा सर्वा कथ्यते। अवस्था विशेषस्य अतीतानागत्वात् अवस्थातुः अतीतानागतत्वम् इति प्रागेव वर्तते। अस्त्यत्र अत्र पुनः अग्रे विचारः भवति। अवस्था विशेषस्य अतीतानागत्वात् अवस्थातुः अतीतानागतत्वम् इति प्रागेव कथितं वर्तते। यदा अवस्था विशेषस्य अतीतत्वं वर्तते अनागतत्वं वर्तते तदा अवस्थातुः अपि अतीतत्वम् अनागतत्वं भवितुम् अर्हति। अत्र भाष्यकारः यत् कथयति अस्त्यत्र वर्तमानकालः अस्ति अर्थात् वर्तमानकालस्य निर्देशः अस्ति इत्यादि न जायते। अतः वर्तमानकाले एव कार्यं स्यात् भविष्यतिकाले भूतकाले च न भवेत् इति तात्पर्यम् एतस्य। चोदकः इति प्रयोगः अत्र दत्तः वर्तते। किं तस्य तात्पर्यम्? अत्र एतस्य विषये भाष्यकारः कैयटः कथयति गोमान् इत्यादौ वर्तमान सत्तायुक्तः प्रकृत्यर्थः प्रतीयते एव। गोमान् इत्यादौ वर्तमान सत्तायुक्तः प्रकृत्यर्थः अत्र प्रतीयते एव। अस्ति हि भवन्ति परः इत्यतरङ्गत्वात् सत्तायाः तथा च प्रत्ययान्तादेव शब्दशक्ति स्वाभाव्यात् प्रकृत्यर्थ सत्तावगमात् सत्तावाचि पदस्य अप्रयोगः तस्य प्रयोगः एव न स्यात्। तस्मात् अंगीकृत सत्ता प्रकृत्यर्थः प्रत्ययार्थम् अवच्छिन्नति इति न कर्तव्यमस्ति ग्रहणम्। अग्रे कथयति भाष्यकारः यत् अत्र प्रत्ययान्तादेव शक्ति स्वाभाविक प्रकृत्यर्थ सत्तावाचि पदस्य प्रयोगः न करणीयः। तस्मात् अंगीकृत सत्ता प्रकृत्यर्थः यः अस्ति इत्यादि सः प्रत्यार्थम् अवच्छिन्नति इति न कर्तव्यमस्ति ग्रहणम्। सः प्रत्यार्थम् अवच्छिन्नति अतः अत्र अस्ति ग्रहणं न करणीयम्। चोदक एव कथं तर्हि इत्याशङ्क्य चोदकः कथयितारः यः वर्तते धातु संबंधे इत्यनेन परिह्यते। धातु संबंधे प्रत्ययः। धातु संबंधे प्रत्ययः इत्यस्य तात्पर्यं वदति कैयटः तत्र आरंभ पक्षे प्रत्ययाधिकारे प्रत्ययग्रहणस्य इदं प्रयोजनम्।
आरंभ पक्षे प्रत्याधिकारे प्रत्यय इत्यधिकारे प्रत्ययग्रहण से इदं प्रयोजनं वर्तते अधात्वधिकार विहितानामपि तद्धितानां कालांतरे धातु संबंधे प्रत्ययानां साधुत्वं यथा स्यात् अधात्वधिकारी विहितानामपि यत्र धातोः धातु इत्यधिकारी येषां विधानो नास्ति प्रातिपदिकात् इत्यस्य अधिकारे वर्तते तेषां विधानम्। तो अत्र अधात्वधिकार विहितानां तद्धितानां कालांतरे धातु संबंधे न प्रत्यय एवं रूपेण तत्र तेषां यथा व्याख्यानं जायेत। तो अत्र तद विषय वक्ति अधात्वधिकारी विहितानां तद्धितानां कालांतरे धातु संबंधे साधुत्वं यथा स्यात् यदा तु तत्सूत्रं प्रत्याख्यायते तदा हि स्वकाले एव प्रत्ययः विधीयन्ते यस्मिन् काले प्रयोगः तस्मिन् काले प्रत्ययः विधीयन्ते। तत्र अग्निष्टोम याज्यस्य पुत्रो जनिता अत्र विरुद्ध काल क्रिया संबंधात् अग्निष्टोम याजित्वस्यैव वाक्यार्थवशात् भावित्वं गम्यते अतः भाव विषये भी प्रयोगः भवति। तथा इहापि गोमान आसीत् गोमान भविता इति विरुद्ध काल क्रिया संबंधात् गोमत सत्ता लक्षणावस्था विशेष विषयातीतानागतत्व प्रतीतिः अवस्थातु सत्त्वे असत्त्वे च अर्थात तादृश प्रयोग भवत्येव। तत्र प्रकृत्यर्थस्य वर्तमान सत्ता भाव प्रतीतौ अपि शब्द संस्कारस्य अंतरंगस्य अनिवृत्तिः एवं रीत्या प्रयोगोऽपि भवति ज्ञानमपि भवति सर्वमपि जायते। तो एवं रीत्या अत्र एतस्य व्याख्यानं धातु संबंधे प्रत्यय इत्यस्य व्याख्यानं भगवता भाष्यकारेण अत्र विहितम्। एतद् विषये अत्र नागेशः अपि किंचित कथयति। सूत्रे अस्ति इति पदं विनापि शक्ति स्वभावात् मतवादिकार्यं भवितुमर्हति यथा सुवर्थे बहुव्रीहि इति अनुक्तौ अपि द्विदशाः इत्यादि सुजर्थे बहुव्रीहि भवति। एवं अत्रापि तथैव बोध्यम् एवं रूपेण तस्यापि सम्यक् विचारः वर्तते भाष्यकारस्यापि। अग्रे तावत् भाष्यग्रन्थः वर्तते इदं तर्हि प्रयोजनम् अस्ति युक्ताद् यथा स्यात्। प्रयोजनं तस्य वक्ति यत् अस्ति युक्तः यः शब्दः तत्रापि स्यात् अनन्तरादि युक्तान् मा भूत्। अस्ति इत्यनेन युक्तः यः शब्दः यथा गावः सन्ति अस्य अत्र सन्ति इति पदस्य प्रयोगः भवति वृक्षाः सन्ति अस्मिन् इत्यत्रापि अस्ति इत्यस्य सन्ति इत्यस्य धातोः प्रयोगः भवति। एवं रूपेण यत्र अस्त्यर्थस्य प्रयोगः वर्तते तत्र तु मतु प्रत्ययः भवति। यत्र अनन्तर शब्दस्य समीप शब्दस्य वा प्रयोगः भवति तत्र न भवति। यथा गावः सन्ति अस्य तत्र तु प्रयोगः भवति। गावः सन्ति अनन्तराः अस्य गावः सन्ति समीपे अस्य विग्रहेण कार्यं भवति। कथं न कार्यं भवति किं कारणं वर्तते तत्र विषये तु वदामः एव। साम्प्रतम् अत्र विचार्यते गावः अस्य अनन्तरः गावः अस्य समीपे अत्र कार्यं न भवति। कथं यतोहि अत्र एतेषां तत्र किं भवति अस्तिना एव युक्ता तत्र कार्यम् अस्त्युक्तं यन्नास्ति तत्कार्यं न भवति इत्यर्थः इति तात्पर्यम् आयाति। तदा प्रश्नः भवति अथ क्रियमाणेपि अस्ति ग्रहणे इह कस्मान् न भवति गावः अस्य सन्ति अनन्तरा गावः अस्य सन्ति समीपे अत्र कथं न भवति।
उच्यते केवलानाम आगम रहितानाम तत्र तो एवं अत्र क्रियमाणे भी अस्ति ग्रहणे अत्र कथम न भवति गावः अस्य सन्ति अनन्तराः गावः सन्ति समीपे इति प्रश्नः जायते। केवलानाम अनन्तरादीनां भवति अस्ति ग्रहणात् निराशः इति एव रूपेण। भाष्यकारः एतस्य समाधानं वदति असामर्थ्यात्, सामर्थ्यमेव नास्ति। यतो सति सामर्थ्ये वृत्तिविधानं भवति। अत्र तद्धित वृत्तेः विधानं सामर्थ्ये सत्येव स्यात्। असामर्थ्ये न भवति। कथम असामर्थ्यं प्रश्नः भवति। उच्यते सापेक्षम असमर्थं भवति। असमर्थं भवति अर्थात् असमर्थवत् भवति। यत् सापेक्षं भवति तत् असमर्थवत् भवति। यथैव तर्हि क्रियमाणे अस्ति ग्रहणे असामर्थ्यात् अनन्तरादिषु न तत्र समासः करणीयः न तु सम्बन्धः करणीयः इति प्रश्नः अत्र जायते। तो एवं रूपेण अत्र विचार्यते यत् सापेक्षम असमर्थ भवति असामर्थ्यात् अत्र वृत्त्यभावः, अत्र वृत्तिर्न भवति। गावः सन्ति अनन्तराः अस्य एवं रूपेण अत्र न भवति। यथा तर्हि क्रियमाणे अस्ति ग्रहणे असामर्थ्यात् अनन्तरादिषु न भवति एवं क्रियमाणेऽपि न भविष्यति। यथा अस्ति ग्रहणे असामर्थ्यात् अनन्तरादि समास तत्र वृत्ति न भवति एवं अक्रियमाणेऽपि न भवति। अरे तत् अर्थमादाय अपि न भवितुम् अर्हति इति भाष्यस्य तात्पर्यं वर्तते। अग्रे तावत् भाष्यकारः एतद्विषये अपरमपि सम्पादयति। अस्त्यत्र विशेषः, अत्र विशेषः कश्चन वर्तते। क्रियमाणे अस्ति ग्रहणे न अंतरेण तृतीयस्य पदस्य प्रयोगम अनन्तरादयः अर्थः गम्यन्ते। तो एवं अत्र क्रियमाणे अस्ति ग्रहणे न अंतरेण तृतीयस्य पदस्य प्रयोगम अनन्तरादयः अर्थाः गम्यन्ते। अस्ति ग्रहणे क्रियमाणे यावत् एतेषाम् अनन्तरादीनां प्रयोगः न क्रियते तावत् सः अर्थः तत्र न गम्यते इत्यर्थः। अक्रियमाणे पुनः अस्ति ग्रहणे अंतरेणापि तृतीयस्य पदस्य प्रयोगम अनन्तरादयः अर्थाः गम्यन्ते। तात्पर्यम् एतदेव। अग्रे तावत् उच्यते क्रियमाणे अस्ति ग्रहणान्तरेण तृतीयस्य पदस्य प्रयोगम् अनन्तरादयः अर्थाः गम्यन्ते। अक्रियमाणे तु पुनः अस्ति ग्रहणे अंतरेणापि अंतरेणापि तृतीयस्य पदस्य प्रयोगम् अनन्तरादयः अर्थाः गम्यन्ते एवं रूपेण अत्र सूच्यते। तात्पर्यम् एतेषां शब्दानां यत्र प्रयोगः तत्र एव तादृशः अर्थः गम्यते, यत्र अप्रयोगः तत्र अर्थः न गम्यते प्रत्ययेन इति तात्पर्यम् आयाति। अथ इह कस्मान् न भवति चित्रगुः शबलगुः, अत्रापि प्रश्नः जायते। उच्यते अत्र मत्वर्थीय प्रत्ययः अतएव न भवति यतो हि अत्र बहुव्रीहिणः सह प्रत्ययार्थः उक्तः, समाद्धेतुः अत्र प्रत्ययः न भवति। तो एवं अत्र भाष्यकारः असुखीयं सिद्धान्तं प्रस्तौति। सः कथयति यावत् एतेषाम् अनन्तरादीनां प्रयोगः न भवति तावत् तस्य अर्थस्य सम्प्राप्तिर्न भवति। अथ च अस्ति ग्रहणे क्रियमाणे अंतरेणापि तृतीयस्य पदस्य अभावेपि प्रयोगम् अनन्तरादयः अर्थाः गम्यन्ते। अनन्तरादि अर्थाः तत्र तेन प्रयोगेण तत्र सर्वस्रवं ते अवगच्छन्ति, जानन्ति इत्यर्थः। अंतरेणापि तृतीयस्य पदस्य प्रयोगम् अनन्तरादयोः अर्थाः गम्यन्ते। सामर्थ्य
एवं अग्रे तावत् भाष्यकारः कथयति इह कस्मान् न भवति चित्रगुः शबलगुः। अत्र प्रश्नः जायते। चित्राः गावः अस्य, शबलाः गावः यस्य, एवं रूपेण प्रश्नः जायते। तो एवं रीत्या अत्र भाष्यकारः कथयति यत् शिवल चित्रगुः शबलगुः अत्र कथं सन्निकरणम् अस्ति। तदा उच्यते अत्र बहुव्रीहिणा उक्तत्वात् मत्पर्थस्य बहुव्रीहि समासेन सह अर्थः अत्र कथितः भवति। समाधेतो अत्र तद्धिवृत्तिर्न जायते। षष्ठ्यर्थः एव बहुव्रीहि विधानात्। पुनः प्रश्नः भवति अथ इह कस्मान् न भवति चित्रा गावो यस्य सा सन्ति। एवं अत्रापि तथैव बोध्यम् कि तत्र किंचित असामर्थ्यं भवति अस्माकं। कथम असामर्थ्यं? सापेक्षम असमर्थं भवति। यत् सापेक्षं भवति तत् असमर्थं भवति। समुदायात् तर्हि कस्मान् न भवति? तर्हि समुदायात् भवितव्यं। समुदायात् कथं भवति? अप्रातिपदिकत्वात्। यतो हि समासः प्रातिपदिकसंज्ञकं नास्ति। एवं अग्रे तावत् भाष्यकारः एतद् विषये कथयति समुदायात् तर्हि कस्मान् न भवति। समुदाये तु सामर्थ्यं जायते। उच्यते अप्रातिपदिकत्वात्। तत्प्रातिपदिकमेव नास्ति। ननु च भोः आकृतौ शास्त्राणि प्रवर्तन्ते। आकृत विषये शास्त्राणां प्रवृत्तिर्जायते। तद् यथा सुसुपेति वर्तमाने अन्यस्य चान्यस्य च समासः भवति। सूत्रम तो सुसुपा इति वर्तते। सुबन्तः सुबन्तेन सह समस्यते। किन्तु भिन्नाः भिन्नाः सुबन्ताः वर्तन्ते। तत्र परस्परं यथा स्थितौ सत्यां तत्र परमात्मना कार्यं क्रियते। तो एवं रूपेण एतद् विषये विचारे अत्र अतएव भाष्यकारः कथयति सुसुपा इति वर्तमाने अन्यश्चान्यस्य समासः भवति। सत्यमेव एतत् आकृतिस्तु प्रत्येकं परिसमाप्यते। आकृतिः तत्र जाति अत्र जाति इति उक्तं वर्तते। ज्ञाप्रतिपदिकातिथि तावत् तावतः उत्पत्त्या भवितव्यम्। तस्मात् सूत्रात् तस्य ज्ञानं जायते। अवयवे च एतत् परिसमाप्यते न समुदाये। अवयवे च एतत् परिसमाप्यते अर्थात् सा वाक्या परिसमाप्तिः प्रातिपदिके अवयवा चाप्यते। अग्रे तावत् अत्र उच्यते अवयवे च एतत् परिसमाप्यते न समुदाय। अवयव एषा समाप्यते, समुदाय न समाप्यते। एवं एतस्य व्याख्यानम् अत्र कैयटेनापि कृतं वर्तते। भाष्यकारस्तु स्वकीयरीत्या पूर्वमेक उक्तवान्। अधुना विचारे अत्र किम् अग्रे करणीयमस्ति। अत्र प्रत्येकमिति प्रतीकमादाय कैयटः कथयति आश्रयगत एकत्व संख्या विशिष्टा या जातिः सह कार्य अधीयते। अग्रे तावत् उच्यते आश्रयगत एकत्व संख्या विशिष्टा जाति अत्र कार्यम् आश्रियते पशुना यजेत इतिवत्। अत्र ज्ञा प्रातिपदिकात् इत्यनेन एक वचनान्तानां। तो एवं अत्र आश्रयगत एकत्व संख्या विशिष्टा या जाति स एव कार्यः आश्रियते यथा पशुना यजेत इत्यादौ। ज्ञा प्रातिपदिकात् इत्यत्र एक वचनान्तानां
तो एवं व्याप्रातिपदिकात् इत्यत्र एक वचनान्तानां समाहारे निर्देशात् गुणे संख्यायाः अविवक्षितत्वात् एकैकमात्रम्। तो एवं अत्र विचारं स्वकीयं कैयटः अपि प्रस्तुतवान्, नागेशभट्टः अपि तस्यैव समर्थनम् अत्र कृतवान्। अग्रे तावत् भाष्यकारः कथयति हि कस्मान्न भवति पञ्चगावः सन्ति अस्य पञ्चगुर्दशगुः, अत्र कथं न भवति। भाष्यकारः कथयति प्रत्येकम् असामर्थ्यात्, प्रत्येकम् असामर्थ्यं वर्तते अतः न भवति। समुदायात् अप्रातिपदिकत्वात्, समुदायात् अर्थात् अप्रातिपदिकः यः वर्तते शब्दः वर्तते तस्यापि न स्यात्। तो एवं अग्रे तावदुच्यते प्रत्येकम् असामर्थ्यात् समुदायात् प्रातिपदिकत्वात् समासात् समासेन उक्तत्वात्। प्रत्येकम् असामर्थ्यं कथं वर्तते, समुदायात् इत्यस्य अर्थः भवति अप्रातिपदिकत्वात्, समासात् इत्यस्य समासेन उक्तत्वात्। तो यद् उक्तः वर्तते तत्र कार्यं न भवति इति तात्पर्यं वर्तते। हाँ, तो एवं उक्तेपि ही नैतत्सारं भाष्यकारः कथयति नैतत्सारम् उक्ते ही प्रत्यार्थे उत्पद्यते दिगोः तद्धितः। प्रत्यार्थे उक्ते तत्र दिगु समासः तद्धित प्रत्यय इति सर्वे भवन्ति। तद् यथा द्वै मातुरः पाञ्चनापितिः इति प्रयोगः भवति। द्वे मातरौ स्तः यस्य एवं द्वै मातुरः एवं पाञ्चनापितिः इत्यस्यापि तथैव अत्र समासः भवति। फलतः अत्र न कश्चन दोषः इति यद् वक्ति तद्विषये वदामः। उक्तेपि प्रत्यार्थे उत्पद्यते दिगोः तद्धितः। नैष दिगुः कस्तर्हि अत्र बहुव्रीहि समासः अत्र वर्तते। तो अबाधत्वात् दिगुः प्राप्नोति, अंतरंगत्वात् बहुव्रीहि भविष्यति। का अंतरंगता अन्य पदार्थे बहुव्रीहि वर्तते, विशिष्ट पदार्थे। तो एवं अत्र व्याख्यानं वर्तते। अग्रे भाष्यकारः कथयति नैष दिगुः कस्तर्हि बहुव्रीहि अपदत्वात् दिगुः प्राप्नोति, अपवादत्वात् दिगुः प्राप्नोति, अंतरंगत्वात् बहुव्रीहि भविष्यति। कांतरंगता अन्य पदार्थे बहुव्रीहि वर्तते, विशिष्ट अन्य पदार्थे च तद्धिते संज्ञायाम्। तत्र पुनः अग्रे उच्यते अब तत्र बहुव्रीहि समासम् अपवादत्वात् प्रबाध्यत्र दिगु समासः स्यात्। भाष्यकारः कथयति अग्रे समाधानत्वेन अंतरंगत्वात् बहुव्रीहि भविष्यति। प्रश्नः भवति का अंतरंगता। उच्यते अन्य पदार्थे बहुव्रीहि वर्तते, अतः अत्र तद्धितार्थे दिगुः तस्मै चास्य तद्धिते अस्ति ग्रहण क्रियते इत्यर्थः। तो एवं भूयान् व्याख्यानं तत्र भूयः व्याख्यानम् एतस्य कठिनं च वर्तते। अद्य अत्रैव विरम्यते। पुनः आगामिनि दिने एतस्य विषये वयं विचारं करिष्यामः। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।